विराजिते मनकामना त्रिपुरा सुन्दरी पूजिते माना सरोवर दामोदर नीलकण्ठनागकुण्डादि पावते गणानि मानवी श्वेत गण्डकी कृष्ण गण्डकी नारायणी त्रिशूल गंगा सुब्रह्मौषधि स्वप्नकौशिकी वाग्मती विष्णुमती ब्रह्मपुत्र सरयुरापत्यादीनां परमपवित्रविराजिते शालग्रामबाणलिङ्ग प्रतिष्ठिते हिमवद्दक्षिणपार्श्वे हेमुनिना पालिते नेपालदेशे श्री पशुपतिनाथ विराजिते पशुपते प्रियकाव्यस्य पश्चिमदिग्भागे श्रीकृष्णकन्या पश्चिमदिग्भागे दानघोडाय मण्डलान्तर्गत अम्बापुरग्रामे माता सतीदेवी दक्षिणकोणपतनस्थले अम्बिकेश्वरी भगवती सतीपीठ परिसरगर्भे इयं पुण्यभूमौ षष्ठी संवत्सरामस्य सिद्धान्तनाम संवत्सरे श्री सूर्य उत्तरायणे चन्द्रमा दक्षिणायने मासमासे ज्येष्ठमासे कृष्णपक्ष शनिवासरायतायां पञ्चम्यां शिवपूर्णतिथौ श्री सूर्य वृषराशि स्थिते श्री चन्द्रमसि धनुराशि स्थिते श्री देवगुरु मिथुनराशि स्थिते श्री शुक्रहेषु नायकास्थानेषु स्वस्यमं गणगण विशेषणायां शुभपूर्णतिथौ आफ्नो पुत्र अनि नाम।